अध 35 सर्गः। श्रीगुरुभ्यो नमः। तां तु रामकथां श्रुत्वा वैदेही वानरर्षभात् उवाच वचनं सान्त्वम् इदं मधुरया गिरा। क्व ते रामेण संसर्गः कथं जानासि लक्ष्मणं वानराणां नराणां च कथमासीत् समागमः। यानि रामस्य लिङ्गानि लक्ष्मणस्य च वानरा तानि भूयः समाचक्ष्व न मां शोकः समाविशेत्। कीदृशं तस्य संस्थानं रूपं रामस्य कीदृशं कथमूरु कथं बाहु लक्ष्मणस्य च संशमे। एवमुक्तस्तु वैदेह्या हनुमान् मारुतात्मजः ततो रामं यथातत्त्वम् आख्यातुमुपचक्रमे। जानन्ति बत दिष्ट्या मां वैदेही परिपृच्छसि भर्तुः कमलपत्राक्षि संस्थानं लक्ष्मणस्य च। यानि रामस्य चिह्नानि लक्ष्मणस्य च यानि वै लक्षितानि विशालाक्षि वदत शृणु तानि मे। रामः कमलपत्राक्षः सर्वसत्त्वमनोहरः रूपदाक्षिण्यसम्पन्नः प्रसूतो जनकात्मजे। तेजसादित्यसंकाशः क्षमया पृथिवी समः बृहस्पतिसमो बुद्ध्या यशसा वासवोपमः। रक्षिता जीवलोकस्य स्वजनस्याभिरक्षिता रक्षिता स्वस्य वृत्तस्य धर्मस्य च परं तपः। रामो भामिनिलोकस्य चातुर्वर्ण्यस्य रक्षिता मर्यादानां च लोकस्य कर्ता कारयिता च सः। अर्चिष्मानर्चितोऽत्यर्थं ब्रह्मचर्यव्रते स्थितः साधूनामुपकारग्नः प्रचारग्नश्च कर्मणां राजविद्या विनीतश्च ब्राह्मणानामुपासिता। श्रुतवान् शीलसम्पन्नो विनीतश्च परं तपः यजुर्वेदविनीतश्च वेदविद्भिः सुपूजितः। धनुर्वेदे च वेदेषु वेदाङ्गेषु च निष्ठितः। विपुलांसो महाबाहुः कम्बुग्रीवः सुभाननः गूढजत्रुः सुताम्राक्षो रामो देवि जनैः श्रुतः। दुन्दुभिस्वननिर्घोषः स्निग्धवर्णः प्रतापवान् समः समविभक्ताङ्गो वर्णं श्यामं समाश्रितः। त्रिस्थिरः त्रिप्रलम्बश्च त्रिसमः त्रिषु चोन्नतः त्रिताम्रः त्रिषु च स्निग्धो गम्भीरः त्रिषु नित्यसः। त्रिवलीवान् त्र्यवनतः चतुर्व्यङ्गः त्रिशीर्षवान् चतुष्कलः चतुर्लेखः चतुष्किष्कुः चतुस्समः। चतुर्दश समद्वन्द्वः चतुर्दंष्ट्रः चतुर्गतिः महोष्ठहनुनासश्च पञ्चस्निग्धः अष्टवंशवान्। दशपद्मो दशबृहत् त्रिभिर्व्याप्तो द्विशुक्लवान्। षडुन्नतो नवतनुः त्रिभिर्व्याप्नोति राघवः त्रिभिर्व्याप्नोति राघवः। सत्यधर्मपरः श्रीमान् संग्रहानुग्रहे रतः देशकालविभागज्ञः सर्वलोकप्रियं वदः।
भ्राता च तस्य द्वैमात्रः सौमित्रिरपराजितः अनुरागेण रूपेण गुणैश्चैव तथाविधः स सुवर्णच्छविः श्रीमान् रामस्यामो महायशाः तावुभौ नरसार्दूलौ त्वद्दर्शनसमुत्सुकौ विचिन्वन्तौ महीं कृष्णाम् अस्माभिरभिसंगतौ त्वामेव मार्गमाणौ तौ विचरन्तौ वसुन्धराम् ददर्शतुर्मृगपतिम् पूर्वजेनावरोपितम् ऋष्यमूकस्य पृष्ठेत् बहुपादपसङ्कुले भ्रातुर्भयार्तमासीनं सुग्रीवं प्रियदर्शनं वयं तु हरिराजं तं सुग्रीवं सत्यसंगरं परिचर्यास्महे राज्यात् पूर्वजेनावरोपितं ततस्तौ चिरवसनौ धनुप्रवरपाणिनौ ऋष्यमूकस्य शैलस्य रम्यं देशमुपागतौ स तौ दृष्ट्वा नरव्याघ्रौ धन्विनौ वानरर्षभः अवप्लुतो गिरेस्तस्य शिखरं भयमोहितः ततः स शिखरे तस्मिन् वानरेन्द्रो व्यवस्थितः तयोः समीपं मामेव प्रेषयामास सत्वरम् तावहं पुरुषव्याघ्रौ सुग्रीववचनात् प्रभु रूपलक्षणसम्पन्नौ कृताञ्जलिरुपस्थितः तौ परिज्ञाततत्त्वार्धौ मया प्रीतिसमन्वितौ पृष्ठमारोप्य तं देशं प्रापितौ पुरुषर्षभौ निवेदितौ च तत्त्वेन सुग्रीवाय महात्मने तयोः अन्योन्यसल्लापाद्भृशं प्रीतिरजायत ततस्तौ प्रीतिसम्पन्नौ हरीश्वर नरेश्वरौ परस्परकृताश्वासौ कथया पूर्ववृत्तया ततः स सान्त्वयामास सुग्रीवं लक्ष्मणाग्रजः स्त्रीहेतोर्वालिना भ्रात्रा निरस्तमुरुतेजसा ततस्त्वन्नासजं शोकं रामस्याक्लिष्टकर्मणः लक्ष्मणो वानरेन्द्राय सुग्रीवाय न्यवेदयत् सश्रुत्वा वानरेन्द्रस्तु लक्ष्मणेन ईरितं वचः तदासीन्निष्प्रभोऽत्यर्धं गृहग्रस्त इवांसुमान् ततस्त्वद्गात्रशोभीनि रक्षसा ह्रियमाणया यान्याभरणजालानि पातितानि महीतले तानि सर्वाणि रामाय आनीय हरियूधपाः संहृष्टा दर्शयामासुः गतिं तु न विदुस्तव तानि रामाय दत्तानि मयैवोपहृतानि च स्वनवं च वकीर्णानि तस्मिन् विगतचेतसि तान्यं के दर्शनीयानि कृत्वा बहुविधं तव तेन देवप्रकाशेन देवेन परिदेवितम् पश्यतस्तानि रुदतस्ताम्यतश्च पुनः पुनः प्रादीपयन् दाशरथेस्तानि शोकहुताशनं शयितं च चिरं तेन दुःखार्तेन महात्मना मयापि विविधैर्वाक्यैः कृच्छ्रादुत्थापितः पुनः तानि दृष्ट्वा महाबाहुः दर्शयित्वा मुहुर्मुहुः राघवः सह सौमित्रिः सुग्रीवे सन्न्यवेदयत् स तव दर्शनादार्ये राघवः परितप्यते
महता ज्वलता नित्यम् अग्निनेवाग्निपर्वतः अग्निना इवाग्निपर्वतः त्वत्कृते तमनिद्रा च शोकश्चिन्ता च राघवं तापयन्ति महात्मानम् अग्न्यगारमिवाग्नयः तव अदर्शन शोकेन राघवः प्रविचाल्यते महता भूमिकम्पेन महानिवसिलोच्चयः काननानि सुरम्याणि नदीः प्रस्रवणानि च चरन् न रतिमाप्नोति त्वामपश्यन् नृपात्मजे स त्वां मनुजशार्दूलः क्षिप्रं प्राप्स्यति राघवः समित्रबान्धवं हत्वा रावणं जनकात्मजे सहितौ रामसुग्रीवौ उभौ अकुरुतां तदा समयं वालिनं हन्तुं तव चान्वेषणं तथा ततस्ताभ्यां कुमाराभ्यां वीराभ्यां सहरीश्वरः किष्किन्धां समुपागम्य वाली युद्धे निपातितः ततो निहत्य तरसा रामो वालिनमाहवे सर्वक्षहरिसंघानां सुग्रीवम् अकरोत्पतिम् रामसुग्रीवयोरैक्यं देवि एवं समजायत हनुमन्तं च मां विद्धि तयोर्दूतमिहागतम् स्वराज्यं प्राप्य सुग्रीवः समानीय हरीश्वरान् त्वदर्धं प्रेषयामास दिशो 10 महाबलान् आदिष्टा वानरेन्द्रेण सुग्रीवेण महोजसा अद्रिराजप्रतीकासा सर्वतः प्रस्थिता महीम् ततस्ते मार्गमाणा वै सुग्रीववचनातुराः चरन्ति वसुधां कृष्णां वयम् अन्ये च वानराः अंगदो नाम लक्ष्मीवान् वालिसूनुर्महाबलः प्रस्थितः कपिशार्दूलः त्रिभागबलसंवृतः तेषां नो विप्रणष्टानां विंझे पर्वतसत्तमे भृशं शोकपरीतानाम् अहो रात्रगणा गताः ते वयं कार्यनैरास्यात् कालस्यातिक्रमेण च भयाच्च कपिराजस्य प्राणां त्यक्तुं व्यवस्थिताः विचित्य वनदुर्गाणि गिरिप्रस्रवणानि च अनासाद्य पदं देव्याः प्राणां त्यक्तुं समुद्यताः ततः तस्य गिरेः मूर्ध्नि वयं प्रायम् उपास्महे दृष्ट्वा प्रायोपविष्टांश्च सर्वान् वानरपुङ्गवान् भृशं शोकार्णवे मग्नः पर्यदेव यदं गदः तव नाशं च वैदेही वालिनश्च वधं तथा प्रायोपवेशमस्माकं मरणं च जटायुषः तेषां न स्वामि सन्देशान् निराशानां मुमूर्षतां कार्यहेतोरिवायातः शकुनिः वीर्यवान् महान् गृध्रराजस्य सोदर्यः सम्पातिर्नाम गृध्रराट् श्रुत्वा भ्रातृवधं कोपात् इदं वचनमब्रवीत् यवीयान् केन मे भ्राता हतः क्वच निपातितः एतदाख्यातुमिच्छामि भवद्भिः वानरोत्तमाः अंगदो अकथयत् तस्य जनस्थाने महद्वधं
रक्षसा भीमरूपेण त्वामुद्दिश्य यथा तथं जटायुषो वधं श्रुत्वा दुःखितः अरुणात्मजः दुःखितः सः अरुणात्मजः त्वां सशंस वरारोहे वसन्तीं रावणालये तस्य तद्वचनं श्रुत्वा सम्पातेः प्रीतिवर्धनम् अंगदप्रमुखास्तूर्णं ततः सम्प्रस्थिता वयम् तस्य तद्वचनं श्रुत्वा सम्पातेः प्रीतिवर्धनम् अंगदः प्रमुखास्तूर्णं ततः सम्प्रस्थिता वयम् विन्ध्यादुत्थाय सम्प्राप्ता सागरस्यान्तमुत्तरं त्वद्दर्शनकृतोत्साहो हृष्टास्तुष्टाः प्लवङ्गमाः अंगदप्रमुखाः सर्वे वेलोपान्तमुपस्थिताः चिन्तां जग्मुः पुनर्भीताः त्वद्दर्शनसमुत्सुकाः अधाहं हरिसैन्यस्य सागरं प्रेक्ष्यसीदतः व्यवधूय भयं तीव्रं योजनानां शतं प्लुतः लङ्का चापि मया रात्रौ प्रविष्टा राक्षसाकुला रावणश्च मया दृष्टः त्वं च शोकपरिप्लुता एतत्ते सर्वमाख्यातं यथावृत्तम् अनिन्दिते अभिभाषस्व मां देवि दूतो दाशरथेरहम् तं मां रामकृतोद्योगं त्वन्निमित्तम् इहागतं सुग्रीवसचिवं देवि बुध्यस्व पवनात्मजम् सुग्रीवसचिवं देवि बुध्यस्व पवनात्मजम् कुशली तव काकुत्स्थः सर्वशस्त्रभृतां वरः गुरोराराधने युक्तो लक्ष्मणश्च सुलक्षणः तस्य वीर्यवतो देवि भर्तुस्तव हिते रतः अहमेकस्तु सम्प्राप्तः सुग्रीववचनादिह मयेयम् असहायेन चरता कामरूपिणा दक्षिणादिगनुक्रान्ता त्वन्मार्गविचयैषिणा दिश्चाहं हरिसैन्यानां त्वन्नाशम् अनुशोचताम् अपनेष्यामि सन्तापं तवाभिगमशंसनात् दिष्ट्या हि मम न व्यर्थं देवि सागरलङ्घनं प्राप्स्याम्यहमिदं दिष्ट्या त्वद्दर्शनकृतं यशः राघवश्च महावीर्यः क्षिप्रं त्वामभिपत्स्यते समित्रबान्धवं हत्वा रावणं राक्षसाधिपम् माल्यवान् नाम वैदेही गिरीणामुत्तमो गिरिः ततो गच्छति गोकर्णं पर्वतं केसरी हरिः स च देवर्षिभिर्दिष्टः पिता मम महाकपिः तीर्थे नदीपतेः पुण्ये शम्भसादनमुद्धरत् तस्याहं हरिणः क्षेत्रे जातो वातेन मैथिली हनुमानिति विख्यातो लोके स्वेनैव कर्मणा विश्वासार्थं तु वैदेही भर्तुरुक्ता मया गुणाः अचिराद् राघवो देवी त्वामितो नयिता नघे एवं विश्वासिता सीता हेतुभिः शोककर्षिता उपपन्नैरभिज्ञानैः दूतं तमवगच्छति अतुलं च गता हर्षं प्रहर्षेण च जानकी नेत्राभ्यां वक्रपक्ष्माभ्यां मुमोचानन्दजं जलं
चारु तद्वदनं तस्याः ताम्रशुक्लायते क्षणम् अशोभत विशालाक्ष्या राहुमुक्त इवोडुराट् हनुमन्तं कपिं व्यक्तं मन्यते नान्यधेति सा अधोवाच हनुमांस्तामुत्तरं प्रियदर्शनाम् एतत्ते सर्वमाख्यातं समाश्वसि मैथिली किं करोमि कथं वा ते रोचते प्रतियाम्यहम् हते असुरे संयति शम्बसादने कपिप्रवीरेण महर्षिचोदनात् ततोऽस्मि वायुप्रभवो हि मैथिली प्रभावतस्तत्प्रतिमश्च वानरः शुभम्। समस्तलोकाः सुखिनो भवन्तु।